नमः संस्कृताय मित्रों। आप सभी का हमारे इस संस्कृत साहित्य यूट्यूब चैनल में हार्दिक स्वागत है। जैसा कि आप लोग जानते हैं कि हम संस्कृत की विविध प्रतियोगी परीक्षाओं में लगे लघु लघु ग्रंथों का वाचन पारायण कर रहे हैं। उसी क्रम में आज हम लोग सिद्धांत कौमुदिस्थ भट्टोजी दीक्षित कृत कारक प्रकरण का वाचन करेंगे। आइए। अथ कारक प्रकरणम। प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे प्रथमा नियतोपस्थितिकः प्रातिपदिकार्थः। मात्र शब्दस्य प्रत्येकं योगः प्रातिपदिकार्थ मात्रे लिंगमात्राद्याधिक्ये संख्यामात्रे च प्रथमा स्यात्। उच्चैः नीचैः कृष्णः स्त्रीः ज्ञानम्। अलिङ्गा नियतलिङ्गाश्च प्रातिपदिकार्थमात्र इत्यस्योदाहरणम्। अनियतलिङ्गास्तु लिङ्गमात्राधिक्यस्य। तटः तटीतटं। परिमाणमात्रे द्रोणो व्रीहिः। द्रोणरूपं यत् परिमाणं तत्परिच्छिन्नो व्रीहिरित्यर्थः। प्रत्यार्थे परिमाणे प्रकृत्यर्थो अभिधेयेन संसर्गेण विशेषणम्। प्रत्यार्थस्तु परिच्छेदप्रच्छेदकभावेन व्रीहौ विशेषणम् इति विवेकः। वचनं संख्या एकौ द्वौ बहवः इह उक्तार्थत्वाद् विभक्तेः अप्राप्तौ वचनं संबोधने च इह प्रथमा स्यात् हे राम इति प्रथमा। कारके इत्यधिकृत्य कर्तुरीप्सिततमं कर्म। कर्तुः क्रियया आप्तुमिष्टतमं कारकं कर्मसंज्ञं स्यात्। कर्तुः किं माशेष्वं बध्नाति। कर्मणि ईप्सिता माशाः न तु कर्तुः। तमपग्रहणं किं पैसा ओदनं भुङ्क्ते। कर्मित्यनिवृत्तौ पुनः कर्मग्रहणम् आधारनिवृत्त्यर्थम्। अन्यथा गेहं प्रवसति इत्यत्रैव स्यात्। अनभिहिते इत्यधिकृत्य कर्मणि द्वितीया। अनुक्ते कर्मणि द्वितीया स्यात्। हरिं भजति। अभिहिते तु कर्मणि प्रातिपदिकार्थमात्रे इति प्रथमैव। अभिधानं तु प्रायेण तिङ् कृत्तद्धितसमासैः। तिङ् हरिः सेव्यते कृत् लक्ष्म्या सेवितः तद्धितः शतेन क्रीतः सत्यः। समासः प्राप्त आनन्दो यमसः प्राप्तानन्दः क्वचित् निपात्येन अभिधानं। यथा विषवृक्षोऽपि संवर्ध्य स्वयं क्षेत्तुमसाम्प्रतं। साम्प्रतम् इत्यस्य हि युज्यते इत्यर्थः। तथा युक्तं चानीप्सितम्। ईप्सिततमवत् क्रियया युक्तम् अनीप्सितमपि कारकं कर्मसंज्ञं स्यात्। ग्रामं गच्छस्तृणं स्पृशति। ओदनं भुञ्जानो विषं भुङ्क्ते। अकथितञ्च आपदानादिविशेषैः अविवक्षितं कारकं कर्मसंज्ञं स्यात्। द्विह्याच् पच दण्ड रुधि प्रच्छि चिब्रु शासुजि मत्थमुषां कर्मयुक् स्यात् अकथितं तथा श्यान्निह्रीकृष्वहां। द्वादीनां द्वादशानां तथा निप्रभृतीनां चतुर्णां कर्मणा यदुच्यते तदेव अकथितं कर्म इति परिगणनं कर्तव्यमित्यर्थः। गां दोग्धीपयः वलिं याचते वसुधाम्। अविनीतं विनयं याचते। तण्डुलानोदनं पचति। गर्गाञ्छतं दण्डयति। व्रजम् अवरुणद्धि गां। माळवकं पन्थानं पृच्छति। वृक्षम् अवचिनोति फलानि। माळवकं धर्मं ब्रूते शास्ति वा। शतं जयति देवदत्तं। सुधां क्षीरनिधिं मथनाति। देवदत्तं शतं मुष्णाति। ग्रामम् अजां नयति हरति कर्षति वहति वा। अर्थनिबन्धनीयं संज्ञा। वलिं भिक्षते वसुधां। माळवकं धर्मं भाषते। अभिधत्ते वक्तीत्यादि। कारकं किं माळवकस्य पितरं पन्थानं पृच्छति। अकर्मकधातुर्भिर्योगे देशः कालो भावो गन्तव्योऽध्वा च कर्मसंज्ञक इति वाच्यं। कुरुन्स्वपति मासमास्ते। गोदोहमास्ते क्रोशमास्ते। गतिबुद्धिप्रत्यवसानार्थशब्दकर्माकर्मकाणाम् अणिकर्ताषाणौ। गत्यद्यर्थानं शब्दकर्मणाम् अकर्मणां चाणौ यः कर्ता शाणौ कर्म स्यात्। शत्रून् गमयत् स्वर्गं वेदार्थं स्वान् वेदयत्। आशयच्चामृतं देवान् वेदम् अध्यापयत् विधिम्। आशयत् सरले पृथिवीं यः समे श्रीर्हरिर्गतिः। गतीत्यादि किं पाचत्योदनं देवदत्तेन। अण्यन्तानां किं गमयति देवदत्तो यज्ञदत्तं तमपरः प्रयुङ्क्ते। गमयति देवदत्तेन यज्ञदत्तं विष्णुमित्रः। निवह्योर्नः नाययति वाह्यति वा भारं भृत्येन। नियन्त्रिकर्तृकस्य वहेरनिषेधः। वाह्यति रथं वाहनसूतः। आदिखाद्योर्न आदयति खादयति वा अण्डं बटुना। भक्षेः अहिंसार्थस्य न भक्षयत्यन्नं बटुना।
अहिंसार्थस्य किं भक्ष्यति विलिर्वरदानशस्यम् जलपति प्रभृतीनाम् उपसंख्यानं जल्पयति भाषयति वा धर्मपुत्रं देवदत्तः दृशेश्च दर्शयति हरिं भक्तान् सूत्रे ज्ञानसामान्यार्थानाम् एव ग्रहणं न तु तद्विशेषार्थानाम् इत्यनेन ज्ञाप्यते। तेन स्मरति जिघ्रति इत्यादीनां न स्मरयति घ्राप्यति देवदत्तेन शब्दायतेर्न शब्दाययति देवदत्तेन धात्वर्थसंगृहीतकर्मत्वेन अकर्मकत्वात् प्राप्तिः येषां देशकालादिभिन्नं कर्म न सम्भवति ते अत्र कर्मकाः न तु अविवक्षितकर्मणोऽपि। तेन मासम् आसयति देवदत्तम् इत्यादौ कर्मत्वं भवति। देवदत्तेन पाचयति इत्यादौ तु न। ह्रीक्रोरन्नतरस्यां ह्रीक्रोरणौ यः कर्ता शाणौ वा कर्मसंज्ञः स्यात् हारयति कारयति वा भृतं भृत्येन वा कटम् अभिवादिदृशोः रात्मनेपदे वेति वाच्यम् अभिवादयते दर्शयते देवं भक्तं भक्तेन वा अधिसिंस्थासां कर्म अधिपूर्वाणाम् येषाम् आधारः कर्म स्यात् अधिशेते अधितिष्ठति अध्यास्ते वा वैकुण्ठं हरिः अभिनिविशश्च अभिनीति तत्सङ्घात् पूर्वस्य विस्तेराधारः कर्म स्यात् अभिनिविशते सन्मार्गं परिक्रीणे सम्प्रदानम् इति सूत्रातिः मण्डूकप्लुतान्यतरस्यां गृह्णात् मण्डूकप्लुत्या अन्यतरस्यां ग्रहणम् अनुवर्त्य व्यवस्थितविभाषाश्रयणात् क्वचित् न पापे अभिनिवेशः उपानवध्याङ्वशः उपाधिपूर्वस्य वसतेः आधारः कर्म स्यात् उपवसति अनुवसति अधिवसति आवसति वा वैकुण्ठं हरिः अभुक्त्यर्थस्य न वने उपवसति उपसर्वतसोः कार्याधिगोपर्यादिषु त्रिषु द्वितीयाम्रेडितान्तेषु ततोऽन्यत्रापि दृश्यते। उभयतः कृष्णं गोपाः सर्वतः कृष्णं धिक्कृष्णा भक्तम् उपरि उपरि लोकं हरिः अध्यधिलोकम् अधोऽधो लोकम् अभितः परितः शमया निक्षाः प्रतियोगेऽपि अभितः कृष्णं परितः कृष्णं ग्रामं शमय निकषालङ्कां हा कृष्णा भक्तं तस्य शोच्यतीत्यर्थः बुभुक्षितं न प्रतिभाति किञ्चित् अन्तरान्तरेण युक्ते आभ्यां योगे द्वितीया स्यात् अन्तरात् वामां हरिः अन्तरेण हरिं न सुखं कर्म प्रवचनीयाः इत्यधिकृत्य अनुर्लक्षणे लक्षणे द्वितीये अनुरुक्तसंज्ञा स्यात् गत्युपसर्गसंज्ञापवादः कर्म प्रवचनीययुक्ते द्वितीया एतेन योगे द्वितीया स्यात् जपमनुप्रावर्षत् हेतुभूतजपोपलक्षितं वर्षणमित्यर्थः परापि हेतौ तृतीया अनेन बाध्यते लक्षणे तम्भूत इत्यादिना सिद्धेः पुनः संज्ञाविधानसामर्थ्यात् तृतीयार्थे अस्मिन् द्वितीये अनुरुक्तसंज्ञा स्यात् नदीम् अनुवसिता सेना नद्या सह सम्बद्धत्यर्थः शीयबन्धने युक्तः हीने हीने द्वितीये अनुप्राग्वत् अनुहरिं सुराः हरेर्हीनात्यर्थः ओधिके च अधिके हीने च द्वितीये उपित्यभ्यं प्राक्संज्ञं स्यात् अधिके सप्तमी वक्ष्यते। हीने उपहरिं सुराः लक्षणे थम्भूताख्यानभागवीप्सासु प्रतिपर्यनवः येष्वर्थेषु विषयभूतेषु प्रत्यादय उक्तसंज्ञाः स्युः। लक्षणे वृक्षं प्रतिपरि अनुवा विद्युतते विद्युत् इत्थम्भूताख्याने भक्तो विष्णुं प्रतिपरि अनुवा भागे लक्ष्मीर्हरिं प्रतिपरि अनुवा हरेर्भाग इत्यर्थः। वीप्सायां वृक्षं वृक्षं प्रतिपरि अनुवा सिञ्चति अत्रुपसर्गत्वाभावात् न षत्वं येषु किं परिषिञ्चति अभिर्भागे भागवर्जे लक्षणादौ अभिरुक्तसंज्ञः स्यात् हरिम् अभिवर्तते भक्तो हरिम् अभि देवं देवम् अभिषिञ्चति अभागे किं यदत्र माम् अभिस्यात् तद्दीयताम् अधिपरि अनर्थकौ उक्तसंज्ञौ स्तः कुतोऽध्यागच्छति कुतः पर्यागच्छति गतिसंज्ञाबाधात् गतिर्गतौ इति निघातो न सुः पूजायां सुसिक्तं सुस्थितम् अनुपसर्गत्वात् नाशः पूजायां किं सुसिक्तं किं स्यात् सुसिक्तं किं तवात्र आक्षेपोऽयम् अतिरतिक्रमणे च अतिक्रमणे पूजायां च अतिः कर्म प्रवचनीयसंज्ञा स्यात् अतिदेवान् कृष्णः अपि पदार्थाः संभावना अनुसर्गगरः समुच्चयेषु येषु द्वितीयेषु अपि रुक्तसंज्ञा स्यात् सर्पिषोऽपि स्यात् अनुपसर्गत्वात् न सः संभावनायां लिङ् तस्या एव विषयभूते भवने कर्तृदौर्लभ्यप्रयुक्तं दौर्लभ्यं द्योतयन् अपि शब्दः स्यात् इत्यनेन सम्बध्यते। सर्पिषा इति षष्ठी तु अपि शब्दबलेन गम्यमानस्य बिन्दोः अवयवावयविभावसम्बन्धे इयमेव हि अपि शब्दस्य पदार्थद्योतकता नाम
द्वितीया तु नाय्यः प्रवर्तते सर्पिषो बिन्दुना योगो न तु अपि न इति उक्तत्वात् अपि स्तुयाद् विष्णुं सम्भावनं शक्त्युत्कर्षम् आविष्कर्तुम् इत्युक्तिः। अपि स्तुहि अन्वसर्गः कामचारानुज्ञा दिग्देवदत्तम् अपि स्तुयाद् वृषलं गरः अपि सिञ्च अपि स्तुहि समुच्चये कालाध्वनोरत्यन्तसंयोगे इह द्वितीया स्यात् मासं कल्याणी मासं धीते मासं गुडधानाः क्रोशं कुटला नदी क्रोशं धीते क्रोशं गृह अत्यन्तसंयोगे किं मासस्य द्विरधीते क्रोशश्चैकदेशे पर्वतः इति द्वितीया। स्वतन्त्रः कर्ता क्रियायां स्वातन्त्र्येण विवक्षितोऽर्थः कर्ता स्यात्। साधकतमं करणं क्रियासिद्धौ प्रकृष्टोपकारकं करणसंज्ञं स्यात्। तमवग्रहणं किं गङ्गायां घोषः कर्तृकरणयोस्तृतीया। अनभिहिते कर्तृकरणे च तृतीया स्यात्। रामेण बाणेन हतो बाली प्रकृत्यादिभ्य उपसंख्यानं प्रकृत्या चारुः प्रायेण याज्ञ गोत्रेण गार्ग्यः समेनैति विषमेणैति द्विद्रोणेन धान्यं क्रीणाति सुखेन दुःखेन वा यातीत्यादि दिवः कर्म च दिवः साधकतमं कारकं कर्मसंज्ञं स्यात् चात्करणसंज्ञम् अक्षयक्षन्वा दिव्यति अपवर्गे तृतीया अपवर्गः फलप्राप्तिः तस्यां द्वितीयायां कालध्वनोरत्यन्तसंयोगे तृतीया स्यात् अह्नाक्रोशेन वा अनुवाको धीतः अपवर्गे किं मासम् अधीतो न यातः सह युक्ते अप्रधाने सहार्थ्येन युक्ते अप्रधाने तृतीया स्यात् पुत्रेण सहागतः पिता एवं साकं सार्धं समं योगेऽपि विनापि तद्योगं तृतीया वृद्धो यूनात्यादि निर्देशात् एनाङ्गविकारः एनाङ्गेन विकृतेन अङ्गिनो विकारो लक्ष्यते ततः तृतीया स्यात् अक्षणाकाणः अक्षिसम्बन्धी काणत्वविशिष्टित्यर्थः अङ्गविकारः किम् अक्षिकाणम् अस्य इत्थं भूतलक्षणे कञ्चित् प्रकारं प्राप्तस्य लक्षणे तृतीया स्यात् जटाभिस्ताप्सः जटाज्ञाप्यताप्सत्वविशिष्टित्यर्थः संज्ञोन्नतरस्यां कर्मणि सम्पूर्वस्य जानातेः कर्मणि तृतीया वा स्यात् पित्रा पितरं वा संजानीते हेतौ हेत्वर्थे तृतीया स्यात् द्रव्यादिसाधारणं निर्व्यापारसाधारणं च हेतुत्वं करणत्वं तु क्रियामात्रविषयं व्यापारनियतं च दण्डेन घटः पुण्येन दृष्टो हरिः फलमपि हेतु अध्ययनेन वसति गम्यमानापि क्रिया कारकविभक्तौ प्रयोजिका अलं श्रमेण साध्यं नास्तीत्यर्थः यः साधनक्रियायां प्रति श्रमः करणं शतेन शतेन वत्सान् पाययति पयः शतेन परिच्छिद्यत्यर्थः अशिष्टव्यवहारे दानः प्रयोगे चतुर्थ्यर्थे तृतीया दास्यात् संयच्छते कामुका धर्मे तु भार्यायै संयच्छति कर्मणा यम् अभिप्रैति सा सम्प्रदानं दानस्य कर्मणा यम् अभिप्रैति सा सम्प्रदानसंज्ञा स्यात् चतुर्थी सम्प्रदाने विप्राय गां ददाति अनविहित इत्येव दीयते अस्मै दानीयो विप्रः क्रियया यम् अभिप्रैति सोऽपि सम्प्रदानं पत्ते शेते कर्मणः करणसंज्ञा सम्प्रदानस्य च कर्मसंज्ञा पशुना रुद्रं यजते पशुं रुद्राय ददातीत्यर्थः रुच्यर्थानां प्रीयमाणः रुच्यर्थानां धातूनां प्रयोगे प्रीयमाणोऽर्थः सम्प्रदानं स्यात् हरे रोचते भक्तिः अन्यकर्तृको अभिलाषो रुचिः हरे निष्ठप्रीतिर्भक्तिः कर्तृ प्रीयमाणः किं देवदत्ताय रोचते मोदकः पथि श्लाघहुनुं स्थाष्पां गीप्समानः येषां प्रयोगे बोधयितुमिष्टः सम्प्रदानं स्यात् गोपीस्मरात् कृष्णाय श्लाघते हुनुते तिष्ठते सपते वा गीप्समानः किं देवदत्ताय श्लाघते पथि धारेरुत्तमर्णः धार्यते हि प्रयोगे उत्तमर्ण उक्तसंज्ञा स्यात् भक्ताय धारयति मोक्षं हरिः उत्तमर्णः किं देवदत्ताय शतं धारयति ग्रामे स्पृहेरीप्सिता स्पृहेतेः प्रयोगे इष्टः सम्प्रदानं स्यात् पुष्पेभ्यः स्पृहयति ईप्सितः किं पुष्पेभ्यो वनि स्पृहयति ईप्सितमात्रे इयं संज्ञा प्रकर्षविवक्षायां तु परत्वात् कर्मसंज्ञा पुष्पाणि स्पृहयति क्रुद्धद्रुहेर्षासूयार्थानां यं प्रतिकोपः क्रुधाद्यर्थानां प्रयोगे यं प्रतिकोपः स उक्तसंज्ञा स्यात् हरय क्रुध्यति द्रुह्यति ईर्ष्यति असूयति यं प्रतिकोपः किं भार्यायाम् ईर्ष्यति मैनामन्नो द्राक्षीदिति क्रोधोऽमर्षा द्रोहोपकारः ईर्षा क्षमा असूया गुणेषु दोषाविष्करणं द्रोहादयोऽपि कोपप्रभवा एव गृह्यन्ते अतो विशेषणं सामान्येन यं प्रतिकोपः इति क्रुद्धद्रोहोरुपसृष्टयोः कर्म सोपसर्गयोः अनयोर्योगे यं प्रतिकोपः तत्कारकं कर्मसंज्ञं स्यात् क्रूरम् अभिक्रुध्यति अभिद्रुह्यति राधिक्षौर्यस्य विप्रश्नः एतयोः कारकं सम्प्रदानं स्यात् यदि यो विविधा प्रश्नः क्रियते कृष्णाय राध्यति ईक्षति वा पृष्ठो गर्गः शुभाशुभं पर्यालोचयतीत्यर्थः प्रत्यग्भ्यां श्रुवः पूर्वस्य कर्ता
आभ्यां परस्य शृणोतेर्योगे पूर्वस्य प्रवर्तनारूपव्यापारस्य कर्ता सम्प्रदानं स्यात्। विप्राय गां प्रति शृणोति आशृणोति वा विप्रेण मह्यं देहि प्रवर्तितस्तत् प्रतिजानीति इत्यर्थः। अनुप्रतिगृणश्च आभ्यां गृह्णातेः कारकं पूर्वव्यापारस्य कर्तृभूतम् उक्तसंज्ञं स्यात्। होत्रे अनुगृह्णाति प्रतिगृह्णाति वा होता प्रथमं संसति तम् अध्वर्युः प्रोत्साहयति इत्यर्थः। परिक्रीणे सम्प्रदानम् अन्यतरस्याम् नियतकालं भृत्या स्वीकरणं परिक्रीणं तस्मिन् साधकतमं कारकं सम्प्रदानसंज्ञं वा स्यात्। शतेन शताय वा परिक्रीतः तादर्थे चतुर्थी वाच्या। मुक्तये हरिं भजति क्लिरपि सम्पद्यमाने च भक्तिर्ज्ञानाय कल्पते सम्पद्यते जायते इत्यादि उत्पातेन ज्ञापिते च वाताय कपिला विद्युत् हितयोगे च ब्राह्मणाय हितं क्रियार्थोपपदस्य च कर्मणि स्थानिनः। क्रियार्थः क्रिया उपपदं यस्य तस्य स्थानिनो अपृज्यमानस्य तुम्नः कर्मणि चतुर्थी स्यात्। फलेभ्यो याति फलान्या हर्तुं यातीत्यर्थः। नमस्कुर्मो नृसिंहाय नृसिंहम् अनुकूलितुम् इत्यर्थः। एवं स्वयंभुवे नमस्कृत्य इत्यादौ अपि तुमर्थाच्च भाववचनात् भाववचनाश्च इति सूत्रेण यो विहितः तदर्थात् चतुर्थी स्यात्। यागाय याति यष्टुं यातीत्यर्थः। नमः स्वस्ति स्वाहा स्वधालम्बषड्योगाच्च एभिर्योगे चतुर्थी स्यात्। हरे नमः उपपदविभक्तेः कारकविभक्तिर्वलीयसी। नमस्करोति देवान् प्रजाभ्यः स्वस्ति अग्नये स्वाहा पितृभ्यः स्वधा अलमिति पर्याप्तग्रहणं। तेन दैत्येभ्यो हरिरलं प्रभुः समर्थः शक्ति इत्यादि। प्रभवादियोगे षष्ठ्यपि साधु तस्मै प्रभवति स येषां ग्रामणि इति निर्देशात्। तेन प्रभुर्बुभुषुर्भुवनत्रयस्य इति सिद्धं। वषडिन्द्राय चकारः पुनर्विधानार्थः। तेन आशीर्विवक्षायां परापि चतुर्थी चाशिषि इति षष्ठीं बाधितुं चतुर्थी भवति। स्वस्ति गोभ्यो भूयात् मन्यकर्मण्यनादरे विभाषा प्राणिषु। प्राणिवर्जी मन्यतेः कर्मणि चतुर्थी वा स्यात् तिरस्कारे। न त्वां तृणं मन्ये तृणाय वा स्नाननिर्देशात् तनादिकयोगे न त्वां तृणं मन्ये अप्राणिषु इत्यपनीय नौकाकान्नशोकसृगालवर्जिष्वपि वाच्यं। तेन न त्वां नावं मन्नं मन्ये इत्यत्र अप्राणित्वेपि चतुर्थी। न त्वं शून्ये मन्ये इत्यत्र प्राणित्वेपि भवत्येव। गत्यर्थकर्मणि द्वितीया चतुर्थ्यौ चेष्टायाम् अनध्वनि। अध्वभिन्ने गत्यर्थानां कर्मणि एते स्तः चेष्टायां। ग्रामं ग्रामाय वा गच्छति चेष्टायां किं मनसा हरिं व्रजति। अनध्वनीति किं पन्थानं गच्छति। गन्त्राधिष्ठिते अध्वनि एव अयं निषेधः। यथा तु उत्पतात् पन्था एव अवाक्रतुम् इष्यते तदा चतुर्थी भवत्येव। उत्पथेन पथि गच्छति ध्रुवमपायपादानम्। अपायो विश्लेषस्तस्मिन् साध्ये ध्रुवम् अवधिभूतं कारकम् अपादानं स्यात्। पादाने पञ्चमी। ग्रामात् आयति धावतो अश्वात् पतति कारकं किं वृक्षस्य पर्णं पतति। जुगुप्सा विराम प्रमादार्थानाम् उपसंख्यानं। पापात् जुगुप्सते विरमति धर्मात् प्रमाद्यति। भित्रार्थानां भयहेतुः भयार्थानां त्रणार्थानां च प्रयोगे भयहेतु अपादानं स्यात्। चोरात् बिभेति चोरात् त्रायते भयहेतु किम् अरण्ये बिभेति त्रायते वा। पराजयेरषोढः पराजय प्रयोगे असंह्योऽर्थोपादानं स्यात्। अध्ययनात् पराजयते ग्लायति इत्यर्थः। अषोढः किं शत्रून् पराजयति अभिभवति इत्यर्थः। वारणार्थानाम् ईप्सितः वारणार्थान् प्रवृत्तिविघातो वारणं। वारणार्थानां धातूनां प्रयोगे ईप्सितोऽर्थोपादानं स्यात्। यवेभ्यो गां वारयति ईप्सितः किं यवेभ्यो गां वारयति क्षेत्रे अन्तर्धौ येनादर्शनम् इच्छति। व्यवधाने सति यत् कर्तृकस्य आत्मनो दर्शनस्य अभावम् इच्छति तदपादानं स्यात्। मातुर्निलीयते कृष्णः अन्तर्धौ किं चोरात् न दिदृक्षते। इच्छति ग्रहणं किम् अदर्शन इच्छायां सत्यां सत्यपि दर्शने यथा स्यात्। देवदत्तात् यज्ञदत्तो निलीयते। आख्यातोपयोगे नियमपूर्वकविद्यास्वीकारे वक्ता प्राक्संज्ञा स्यात्। उपाध्यायात् अधीते उपयोगः किं नटस्य गाथां शृणोति जनीकर्तुः प्रकृति जायमानस्य हेतुः अपादानं स्यात्। ब्रह्मणा प्रजाः प्रजायन्ते भुवः प्रभवः भवरं भूः भूकर्तुः प्रभवः तथा हिमवतो गङ्गा प्रभवति तत्र प्रकाशत इत्यर्थः। ल्यवलोप्य कर्मण्यधिकरणे च
प्रासादात् प्रेक्ष्यते आसनात् प्रेक्ष्यते प्रासादम् आरुह्य आसने उपविश्य प्रेक्ष्यते इत्यर्थः। श्वशुरात् जिह्रेति श्वशुरं वीक्षित्यर्थः। गम्यमानापि क्रिया कारकविभक्तीनां निमित्तं। कस्मात् त्वं नद्याः यतश्चाध्वकाले निर्माणं तत्र पञ्चमी तदुक्तत्वात् अध्वनः प्रथमा सप्तम्यौ कालात् सप्तमी च वक्तव्या। वनात् ग्रामो योजनं योजने वा कार्तिक्या आग्राह्यणि मासे। अन्यारादितरर्थे दिक्शब्दाञ्चुत्तरपदा जाहियुक्ते एतैर्योगे पञ्चमी स्यात्। अन्य इत्यर्थग्रहणम् इतरग्रहणं प्रपञ्चार्थम्। अन्यो भिन्ना इतरो वा कृष्णात् आराद्वनात् ऋते कृष्णात् पूर्वो ग्रामात् दिशि दृष्टः शब्दो दिक्शब्दः तेन सम्प्रति देशकालवृत्तिना योगेऽपि भवति। चैत्रात् पूर्वः फाल्गुनः अवयववाचियोगे तु न तस्य परमामृतम् इति निर्देशात् पूर्वं कायस्य अञ्चुत्तरपदस्य च दिक्शब्दत्वेऽपि षष्ठ्यतसर्थ इति षष्ठीं बाधितुं पृथग्ग्रहणं। प्राक्प्रत्यग्ग्रामात् आच दक्षिणाग्रामात् आहि दक्षिणाहि ग्रामात् अपादाने पञ्चमी इति सूत्रे कार्तिक्याः प्रभृतीति भाष्यप्रयोगात् प्रभृत्यर्थे योगे पञ्चमी भवात् प्रभृति आरभ्य वा सेव्यो हरिः अपपरिवहि इति समासविधानाज्ञापकात् वह्रियोगे पञ्चमी ग्रामाद्वहि अपपरिवर्जने एतौ वर्जने कर्मप्रवचनीयौ स्तः। आङ्मर्यादावचने आङ्मर्यादायाम् उक्तसंज्ञः स्यात्। वचनग्रहणात् अभिविधौ अपि पञ्चम्यपाङ्परिभिः एतैः कर्मप्रवचनीयैर्योगे पञ्चमी स्यात्। अपहरेः परिहरेः संसारः परिरत्रवर्जने लक्षणादौ तु हरिं परि आमुक्तेः संसारः आसकलाद् ब्रह्म प्रतिः प्रतिनिधिः प्रतिदानयोः एतयोः अर्थयोः प्रतिरुक्तसंज्ञा स्यात्। प्रतिनिधिप्रतिदाने च यस्मात् अत्र कर्मप्रवचनीयैर्योगे पञ्चमी स्यात्। प्रद्युम्नः कृष्णात् प्रति तिलेभ्यः प्रति यच्छति मासान् अकर्तॄणे पञ्चमी। कर्तृवर्जितं यदृणं हेतुभूतं ततः पञ्चमी स्यात्। शतात् बद्धः अकर्तरिकिं शतेन बन्धितः। विभाषा गुणे स्त्रियां गुणे हेतौ स्त्रीलिङ्गे पञ्चमी वा स्यात्। जाड्याद् जाड्येन वा बद्धः गुणे किं धनेन कुलं स्त्रियां किं बुद्धया मुक्तः। विभाषा इति योगविभागात् अगुणे स्त्रियां च क्वचित्। धूमाद् अग्निमान् नास्ति घटोऽनुपलब्धेः पृथग् विना नानाभिस्तृतीयान्यतरस्याम्। एभ्रियोगे तृतीया स्यात् पञ्चमी द्वितीये च अन्यतरस्यां ग्रहणं समुच्चयार्थं पञ्चमी द्वितीये च अनुवर्तेते। पृथग्ग्रामेण रामात् रामं वा एवं विना नाना करणे च स्तोकाल्पकृच्छ्रकतिपयस्य असत्ववचनस्य एभ्यो अद्रव्यवचनेभ्यः करणे तृतीया पञ्चम्यो स्तः। स्तोकेन स्तोकाद्वा मुक्तः द्रव्ये तु स्तोकेन विषेण हतः। दूरान्तिकार्थेभ्यो द्वितीया च एभ्यो द्वितीया स्यात् पञ्चमी तृतीये च। प्रातिपदिकार्थमात्रे विधिरयं। ग्रामस्य दूरं दूरात् दूरेण वा अन्तिकम् अन्तिकात् अन्तिकेन वा असत्ववचनस्य इत्यनुवृत्तेन इह दूरः पन्थाः इति पञ्चमी। षष्ठीशेषे कारकप्रातिपदिकार्थव्यतिरिक्तः स्वस्वामिभावादिसम्बन्धः शेषः तत्र षष्ठी स्यात्। राज्ञः पुरुषः कर्मादीनामपि सम्बन्धमात्रविवक्षायां षष्ठ्येव। सतां गतं सर्पिषो जानीते मातुः स्मरति एधोदकस्योपस्कुरुते भजे शम्भोश्चरणयोः। फलानां तृप्ता षष्ठी हेतुप्रयोगे हेतुशब्दप्रयोगे हेतौ द्वितीये षष्ठी स्यात्। अन्नस्य हेतुर्वसति सर्वनाम्नस्तृतीया च। सर्वनाम्नो हेतुशब्दस्य च प्रयोगे हेतौ द्वितीये तृतीया स्यात् षष्ठी च। केन हेतुना वसति कस्य हेतोः निमित्तपर्यायप्रयोगे सर्वासां प्रायदर्शनम्। किं निमित्तं वसति केन निमित्तेन कस्मै निमित्ताय इत्यादि। एवं किं कारणं को हेतु किं प्रयोजनम् इत्यादि। प्रायग्रहणात् सर्वनाम्नः प्रथमाद्वितीये न स्तः। ज्ञानेन निमित्तेन हरिषेभ्यः ज्ञानाय निमित्ताय इत्यादि। षष्ठ्यतसर्थप्रत्ययेन एतद्योगे षष्ठी स्यात्। दिक्शब्द इति पञ्चम्य अपवादः। ग्रामस्य दक्षिणता पुरः पुरस्तात् उपरि उपरिष्ठात् एनपा द्वितीया एनवन्तेन योगे द्वितीया स्यात्। एनपा इति योगविभागात् षष्ठ्यपि दक्षिणेन ग्रामं ग्रामस्य वा एवम् उत्तरेण दूरान्तिकार्थैः षष्ठ्यन्यतरस्याम्। एतैर्योगे षष्ठी स्यात् पञ्चमी च।
दूरं निकटं ग्रामस्य ग्रामाद् वा ज्ञोविदर्थस्य करणे जानाति हि अज्ञानार्थस्य करणे शेषत्वेन विवक्षिते षष्ठी स्यात्। सर्पिषो ज्ञानम् अधिगर्थतेषां कर्मणि येषां कर्मणि शेषे षष्ठी स्यात्। मातुः स्मरणं सर्पिषो दयनम् ईष्टनं वा क्रियः प्रतियतनो गुणाधानं क्रियः कर्मणि शेषे षष्ठी स्यात् गुणाधाने। एधुदकस्योपस्करणं रुजार्थानां भाववचनानाम् अज्वरे भावकर्तृकाणां ज्वरिवर्जितानां रुजार्थानां कर्मणि शेषे षष्ठी स्यात्। चौरस्य रोगस्य रुजा अज्वरे सन्तापयोरिति वाच्यं। रोगस्य चौरज्वरः चोरसन्तापो वा रोगकर्तृकं चोरसम्बन्धिज्वरादिकम् इत्यर्थः। आशिषीनाथः आशिषिः अर्थस्य नाथतेः शेषे कर्मणि षष्ठी स्यात्। सर्पिषो नाथनम् आशिषि इति किं माळवकनाथनं तत्सम्बन्धिनी याञ्च्यात्यर्थः। जासि निप्रहणनाथ क्राथ पिशां हिंसायां हिंसार्थानां येषां शेषे कर्मणि षष्ठी स्यात्। चोरस्य उज्जासनं निप्रौ संहतौ विपर्यस्तौ व्यस्तौ वा चौरस्य निप्रहणनं प्रणिहननं निहननं प्रहणनं वा नट अवस्कन्दने चुरादि चौरस्य उन्नाटनं रोजश्चौरस्य क्रातनं वृषलस्य पेषणं हिंसायां किं धानापेषणं विवहृपणोः समर्थयोः शेषे कर्मणि षष्ठी स्यात्। द्वितीये क्रयविक्रयव्यवहारे च अनयोस्तुल्यार्थता शतस्य व्यवहरणं पणनं वा समर्थयोः किं शलाकाव्यवहारः गणनात्यर्थः। ब्राह्मणपणनं स्तुतिरित्यर्थः। दिवस्तदर्थस्य द्यूतार्थस्य क्रयविक्रयरूपव्यवहारार्थस्य च दिवः कर्मणि षष्ठी स्यात्। शतस्य दिव्यति तदर्थस्य किं ब्राह्मणं दिव्यति स्तौतीत्यर्थः। विभाषोपसर्गे पूर्वयोगापवादः शतस्य शतं वा प्रतिदिव्यति। प्रेष्यब्रुवोर्हविषो देवतासम्प्रदाने देवतासम्प्रदान के अर्थे वर्तमानयोः प्रेष्यब्रुवोः कर्मणो हविर्विशेषस्य वाचकात् शब्दात् षष्ठी स्यात्। अग्नये हविषोपपाया मेधसः प्रेष्य अनुब्रूहि वा कृतोर्थप्रयोगे कालेऽधिकरणे कृत्वर्थानां प्रयोगे कालवाचिन्यधिकरणे शेषे षष्ठी स्यात्। पञ्चकृत्वह्नुभोजनं द्विरह्नुभोजनं शेषे किं द्विरह्न्यध्ययनं कर्तृकर्मणोः कृद्योगे कर्तृकर्मणे च षष्ठी स्यात्। कृष्णस्य कृतिः जगतः कर्ता कृष्णः गुणकर्मणि वेश्यते। नेताश्वस्य स्नुग्धस्य स्नुग्धं वा कृते किं तद्धीते मा भूत्। कृतपूर्वी कटम् उभयप्राप्तौ कर्मणि उभयो प्राप्तिर् यस्मिन् कृते तत्र कर्मणिनेव षष्ठी स्यात्। आश्चर्यो गवां अगोप्येन स्त्रीप्रत्ययोः अककारयोः नायं नियमः। भेदिका विभित्सा वा रुद्रस्य जगतः शेषे विभाषा स्त्रीप्रत्यय इति ऐके विचित्रा जगतः कृति हरे हरिणा वा केचित् अविशेषेण विभाषाम् इच्छन्ति। शब्दानाम् अनुशासनम् आचार्येण आचार्यस्य वा क्तस्य च वर्तमाने वर्तमानार्थस्य क्तस्य योगे षष्ठी स्यात्। न लोक इति निषेधस्य अपवादः अराज्ञा मतो बुद्धा पूजितो वा अधिकरणवाचिनश्च क्तस्य योगे षष्ठी स्यात्। इदम् येषाम् आशितं शयितं गतं भुक्तं वा न लोकाव्ययनिष्ठा खलर्थतॄणां येषां प्रयोगे षष्ठी न स्यात्। लादेशः कुर्वन् कुर्वाणो वा सृष्टिं हरिः हरिं दिदृक्षो अलङ्करिष्णुर्वा उग्दैत्यान् धातुको हरिः कमेरनिषेधः लक्ष्म्या कामको हरिः अव्ययं जगत् सृष्ट्वा सुखं कर्तुं निष्ठा विष्णुना हता दैत्यान् हतवान् विष्णुः। खलर्थः ईषत्करः प्रपञ्चो हरिणा त्रिण् इति प्रत्याहारः सत्रिशांसौ इति त्रिशब्दात् आरभ्य त्रिणो नकारात् सानन् सोमं पवमानः चानस् आत्मानं मन्यमानः सत्रे वेदम् अधीयन् त्रिन् कर्ता लोकान् द्विषः चतुर्वा मुरस्य मुरं वा द्विषन् सर्वोऽयं कारकषष्ठ्याः प्रतिषेधः शेषे षष्ठी तु स्यादेव। ब्राह्मणस्य कुर्वन् नरकस्य जिष्णुः अकेनोर्भविष्यदाधमर्ण्ययोः भविष्यति अकस्य भविष्यदा अधमर्ण्ययोः अर्थेनश्च योगे षष्ठी न स्यात्। शतः पालको अवतरति व्रजमगामी शतं दायी कृत्यानां कर्तरि वा षष्ठी वा स्यात्। मया मम्बाशेभ्यो हरिः कर्तरि इति किं गेयो माळवकः साम्नां भव्यज्ञे इति कर्तरि यद्विधानात् अनभिहितं कर्म अत्र योगो विभज्यते। कृत्यानां
उभयप्राप्तौ इति नः इति चानुवर्तते। तेन नेतव्या वृजं गावः कृष्णेन ततः कर्तरि वा उक्तोऽर्थः तुल्यार्थैः अतुलोपमाभ्यां तृतीयान्नतरस्यां तुल्यार्थैर्योगे तृतीया वा स्यात् पक्षे षष्ठी तुल्या सदृशा समो वा कृष्णस्य कृष्णेन वा अतुलोपमाभ्यां किं तुला उपमा वा कृष्णस्य नास्ति। चतुर्थी चाशिष्यायुष्टमद्रभद्रकुशलसुखार्थहितैः एतदर्थैः योगे चतुर्थी वा स्यात् पक्षे षष्ठी आशिषि आयुष्यं चिरञ्जीवितं कृष्णाय कृष्णस्य वा भूयात्। एवं मद्रं भद्रं कुशलं निरामयं सुखं समर्थप्रयोजनं हितं पथ्यं वा भूयात्। आशिषि किं देवदत्तस्य आयुष्यम् अस्ति। व्याख्यानात् सर्वत्रार्थग्रहणं मद्रभद्रयोः पर्यायत्वात् अन्यतरो न पठनीयः इति षष्ठी। आधारोऽधिकरणं कर्तृकर्मद्वारा तन्निष्ठक्रियया आधारः कारकम् अधिकरणसंज्ञः स्यात्। सप्तम्यधिकरणे च अधिकरणे सप्तमी स्यात्। चकाराद्युरान्तिकार्थिभ्यः औपश्लेषिको वैश्विको अभिव्यापकस्येत्यधारस्त्रिधा। कटे आस्ति स्थाल्यां पचति मोक्षेच्छास्ति सर्वस्मिन्नात्मास्ति वनस्य दूरे अन्तिके वा। दूरान्तिकार्थिभ्य इति विभक्तित्रयेण सह चतस्रो अत्र विभक्तया फलिता। तेन विषयस्य कर्मणि उपसंख्यानम्। अधीतिव्याकरणे अधीतम् अनेन इति विग्रहे इष्टादिभ्यश्चेति कर्तरिणिः साध्वसाधुप्रयोगे च साधु कृष्णो मातरि असाधुर्मातुले निमित्तात् कर्मयोगे निमित्तं यः फलं योगः संयोगसमवायात्मकः। चर्मणि द्विपिनं हन्ति दन्तयोर्हन्ति कुञ्जरं केशेषु चमरीं हन्ति सीम्नि पुष्कलको हतः। हेतु तृतीयात्र प्राप्ता सीमाण्डकोशा पुष्कलको गन्धमृगः। योगविशेषे किं वेतनेन धान्यं लुनाति यस्य च भावेन भावलक्षणं यस्य क्रियया क्रियान्तरं लक्ष्यते तथा सप्तमी स्यात्। गोषु दूह्यमानासु गतः अर्हाणां कर्तृत्वे अनर्हाणाम् अकर्तृत्वे तद्विपरीते च सत्सु तरत्सु असन्त आसते असत्सु तिष्ठत्सु सन्तस्तरन्ति सत्सु तिष्ठत्सु असन्तस्तरन्ति असत्सु तरत्सु सन्तस्तिष्ठन्ति। षष्ठी चानादरे अनादराधिक्ये भावलक्षणे षष्ठीसप्तम्यो स्तः। रुदति रुदतो वा प्राप्राजीत् रुदन्तं पुत्रादिकमनादृत्य सन्न्यस्तवान् इत्यर्थः। स्वामी स्वराधिपति दायाद् असाक्षी प्रतिभू प्रसूतश्च एतैः सप्तभिर्योगे षष्ठीसप्तम्यो स्तः। षष्ठ्याम् एव प्राप्तायां पाक्षिकसप्तम्यर्थं वचनं। गवां गोषु वा स्वामी गवां गोषु वा प्रसूता गा एव अनुभवितुं जातीत्यर्थः। आयुक्तकुशलाभ्यां च सेवायाम् आभ्यां योगे षष्ठीसप्तम्यो स्तः। तात्पर्ये अर्थे आयुक्तो व्यापारितः आयुक्तः कुशलो वा हरिपूजने हरिपूजनस्य वा आसेवायां किम् आयुक्तो गौः शकटे ईशदुक्तीत्यर्थः। यतश्च निर्धारणं जातिगुणक्रियासंज्ञाभिः समुदायात् एकदेशस्य पृथक्करणं निर्धारणं यतस्ततः षष्ठीसप्तम्यो स्तः। नृणां नृषु वा ब्राह्मणः श्रेष्ठः गवां गोषु वा कृष्णा बहुक्षीरा गच्छतां गच्छत्सु वा धावन् शीघ्रः। छात्राणां छात्रेषु वा मित्रः पटुः। पञ्चमी विभक्ते विभागो विभक्तं निर्धार्यमाणस्य यत्र भेद एव तत्र पञ्चमी स्यात्। माथुराः पाटलिपुत्रकेभ्यः आढ्यतराः साधुनिपुणाभ्याम् अर्चायां सप्तम्यप्रतेः। आभ्यां योगे सप्तमी स्याद् अर्चायां न तु प्रतेः प्रयोगे। मातरि साधुनिपुणो वा अर्चायां किं निपुणो राज्ञो भृत्तः यत्तत्त्वकथने तात्पर्यम् अप्रत्यादिभिरिति वक्तव्यम्। साधुर्निपुणो वा मातरं प्रति पर्यनु वा प्रसितोत्सुकाभ्यां तृतीया च। आभ्यां योगे तृतीया स्यात् चात् सप्तम्यौ। प्रसित उत्सुको हरिणा हरौ वा नक्षत्रे च लुपि। नक्षत्रे प्रकृत्यर्थे यो लुप्यसंज्ञया लुप्यमानस्य प्रत्ययस्यर्थः तत्र वर्तमानात् तृतीया सप्तम्यो स्तु अधिकरणे। मूलेन आवाहयेत् देवीं श्रवणेन विसर्जयेत् मूले श्रवणे इति वा लुपि किं पुरुषे शनिः। सप्तमी पंचम्यौ कारकमध्ये शक्तिद्वयमध्ये यौ कालध्वानौ ताभ्याम् एते स्तः। अद्य भुक्त्वायं द्वन्द्वा भोक्ता कर्तृशक्तियोर्मध्ये यं कालः इहस्थोऽयं क्रोशे क्रोशाद्वा लक्ष्यं विद्येत्। कर्तृकर्मशक्तियोर्मध्ये यं देशा अधिकशब्देन योगे सप्तमी पंचम्यो इष्यते तदस्मिन्नधिकम् इति यस्मादधिकम् इति
चासूत्रनिर्देशात् लोके लोकाद्वाधिको हरि अधिरीश्वरे स्वस्वामी सम्बन्धे अधिः कर्मप्रवचनीयसंज्ञा स्यात् यस्माद् अधिकं यस्य चेश्वरवचनं तत्र सप्तमी। अत्र कर्मप्रवचनीययुक्ते सप्तमी स्यात् उपप्रार्धे हरेर्गुणा प्रार्धात् अधिका इत्यर्थः। ऐश्वर्ये तु स्वस्वामिभ्यां पर्यायेण सप्तमी अधिभूमि रामः अधिरामे भूः सप्तमी सौण्डैः इति समासपक्षे तु रामादीना षडक्षत्यादिना ख विभाषा कृ अधिकरोतौ ओ प्राक्संज्ञौ वा स्याद् ईश्वरे अर्थे यदत्र माम् अधिकरिष्यति विनियोक्ष्यत इत्यर्थः। ये विनियोक्तुः ईश्वरत्वं गम्यते अगतित्वात् तिङिचोदात्तवति इति निघातो न इति सप्तमी विभक्ति इति कारक विभक्ति प्रकरणम। नमः संस्कृताय मित्रों, आप सभी ने धैर्यपूर्वक सुना, इसके लिए बहुत बहुत धन्यवाद। जय तु संस्कृतम, जय तु भारतम।